श्रीदेव दीपावली स्तोत्रम्। ओम नमस्तु देवदेवाय त्रिलोकी मंगलाय च कार्तिके पूर्णियां चैव दीपदानं प्रयच्छ मे। गंगायां यत्र देवास्ते दीपान् यन्त्रः समर्पयन् तत्र मां सन्निधिं देहि हर महेश्वर माधव। हरि ब्रह्मा महेशस्य त्रिमूर्तिस्त्रिगुणात्मकः कार्तिके पूर्णिमायां च पूजितो मम दायकः। गंगा स्नानं दीपदानं विष्णुध्यानं विशेषतः यः करोति नरो भक्त्या स याति परमां गतिं। यस्यां रात्रौ दीपानि गंगायां दीप्यते नरः तस्य पुण्यफलं प्राहुर् स्वमेधशतं समम्। कार्तिके मासि पुण्यायां दीपदानं महाफलम्। यः कुर्यात् सर्वपापेभ्यः स मुक्तो नात्र संशयः। तुलसीदलकः पूज्यं विष्णुपादाम्बुजं हरिं। यः पूज्यति भक्त्या तु स याति वैकुण्ठमध्यमम्। शिवपूजां करोति यः कार्तिके पूर्णिमे नरः स पापवर्जितो भूत्वा शङ्करस्य पदं व्रजेत्। देवदेव नमस्तुभ्यं त्रैलोक्यहितकारकः। दीपावलिं प्रयच्छ त्वं मम सौभाग्यवर्धये। ॐ नमस्तु देवदेवाय त्रिलोकी मंगलाय च कार्तिके पूर्णियां चैव दीपदानं प्रयच्छ मे। गंगायां यत्र देवास्ते दीपान् यन्त्रः समर्पयन् तत्र मां सन्निधिं देहि हर महेश्वर माधव। हरि ब्रह्मा महेशस्य त्रिमूर्तिस्त्रिगुणात्मकः कार्तिके पूर्णिमायां च पूजितो मम दायकः। गंगा स्नानं दीपदानं विष्णुध्यानं विशेषतः यः करोति नरो भक्त्या स याति परमां गतिं। यस्यां रात्रौ दीपानि गंगायां दीप्यते नरः तस्य पुण्यफलं प्राहुर् स्वमेधशतं समम्। कार्तिके मासि पुण्यायां दीपदानं महाफलम्। यः कुर्यात् सर्वपापेभ्यः स मुक्तो नात्र संशयः। तुलसीदलकः पूज्यं विष्णुपादाम्बुजं हरिं। यः पूज्यति भक्त्या तु स याति वैकुण्ठमध्यमम्। शिवपूजां करोति यः कार्तिके पूर्णिमे नरः स पापवर्जितो भूत्वा शङ्करस्य पदं व्रजेत्। देवदेव नमस्तुभ्यं त्रैलोक्यहितकारकः। दीपावलिं प्रयच्छ त्वं मम सौभाग्यवर्धये। ॐ नमस्तु देवदेवाय त्रिलोकी मंगलाय च कार्तिके पूर्णियां चैव दीपदानं प्रयच्छ मे। गंगायां यत्र देवास्ते दीपान् यन्त्रः समर्पयन् तत्र मां सन्निधिं देहि हर महेश्वर माधव। हरि ब्रह्मा महेशस्य त्रिमूर्तिस्त्रिगुणात्मकः कार्तिके पूर्णिमायां च पूजितो मम दायकः। गंगा स्नानं दीपदानं विष्णुध्यानं विशेषतः यः करोति नरो भक्त्या स याति परमां गतिं। यस्यां रात्रौ दीपानि गंगायां दीप्यते नरः तस्य पुण्यफलं प्राहुर् स्वमेधशतं समम्। कार्तिके मासि पुण्यायां दीपदानं महाफलम्। यः कुर्यात् सर्वपापेभ्यः स मुक्तो नात्र संशयः। तुलसीदलकः पूज्यं विष्णुपादाम्बुजं हरिं। यः पूज्यति भक्त्या तु स याति वैकुण्ठमध्यमम्। शिवपूजां करोति यः कार्तिके पूर्णिमे नरः स पापवर्जितो भूत्वा शङ्करस्य पदं व्रजेत्। देवदेव नमस्तुभ्यं त्रैलोक्यहितकारकः। दीपावलिं प्रयच्छ त्वं मम सौभाग्यवर्धये। ॐ नमस्तु देवदेवाय त्रिलोकी मंगलाय च कार्तिके पूर्णियां चैव
दीपदानं प्रयच्छ मे। गंगायां यत्र देवास्ते दीपान यंत्रः समर्पयन् तत्र मां सन्निधिं देहि हर महेश्वर माधव। हरि ब्रह्मा महेशस्य त्रिमूर्तिस्त्रिगुणात्मकः कार्तिके पूर्णिमायां च पूजितो मम दायकः। गंगा स्नानं दीपदानं विष्णुध्यानं विशेषतः यः करोति नरो भक्त्या स याति परमां गतिम्। यस्यां रात्रौ दीपानि गंगायां दीप्यते नरः तस्य पुण्यफलं प्राहुर् स्वमेधशतं समम्। कार्तिके मासि पुण्यायां दीपदानं महाफलम्। यः कुर्यात् सर्वपापेभ्यः स मुक्तो नात्र संशयः। तुलसीदलकः पूज्यं विष्णुपादाम्बुजं हरिं। यः पूज्यति भक्त्या तु स याति वैकुण्ठमध्यमम्। शिवपूजां करोति यः कार्तिके पूर्णिमे नरः स पापवर्जितो भूत्वा शङ्करस्य पदं व्रजेत्। देवदेव नमस्तुभ्यं त्रैलोक्यहितकारकः। दीपावलिं प्रयच्छ त्वं मम सौभाग्यवर्धये। ॐ नमस्तु देवदेवाय त्रिलोकीमङ्गलाय च। कार्तिके पूर्णियां चैव दीपदानं प्रयच्छ मे। गंगायां यत्र देवास्ते दीपान यंत्रः समर्पयन् तत्र मां सन्निधिं देहि हर महेश्वर माधव। हरि ब्रह्मा महेशस्य त्रिमूर्तिस्त्रिगुणात्मकः कार्तिके पूर्णिमायां च पूजितो मम दायकः। गंगा स्नानं दीपदानं विष्णुध्यानं विशेषतः यः करोति नरो भक्त्या स याति परमां गतिम्। यस्यां रात्रौ दीपानि गंगायां दीप्यते नरः तस्य पुण्यफलं प्राहुर् स्वमेधशतं समम्। कार्तिके मासि पुण्यायां दीपदानं महाफलम्। यः कुर्यात् सर्वपापेभ्यः स मुक्तो नात्र संशयः। तुलसीदलकः पूज्यं विष्णुपादाम्बुजं हरिं। यः पूज्यति भक्त्या तु स याति वैकुण्ठमध्यमम्। शिवपूजां करोति यः कार्तिके पूर्णिमे नरः स पापवर्जितो भूत्वा शङ्करस्य पदं व्रजेत्। देवदेव नमस्तुभ्यं त्रैलोक्यहितकारकः। दीपावलिं प्रयच्छ त्वं मम सौभाग्यवर्धये। ॐ नमस्तु देवदेवाय त्रिलोकीमङ्गलाय च। कार्तिके पूर्णियां चैव दीपदानं प्रयच्छ मे। गंगायां यत्र देवास्ते दीपान यंत्रः समर्पयन् तत्र मां सन्निधिं देहि हर महेश्वर माधव। हरि ब्रह्मा महेशस्य त्रिमूर्तिस्त्रिगुणात्मकः कार्तिके पूर्णिमायां च पूजितो मम दायकः। गंगा स्नानं दीपदानं विष्णुध्यानं विशेषतः यः करोति नरो भक्त्या स याति परमां गतिम्। यस्यां रात्रौ दीपानि गंगायां दीप्यते नरः तस्य पुण्यफलं प्राहुर् स्वमेधशतं समम्। कार्तिके मासि पुण्यायां दीपदानं महाफलम्। यः कुर्यात् सर्वपापेभ्यः स मुक्तो नात्र संशयः। तुलसीदलकः पूज्यं विष्णुपादाम्बुजं हरिं। यः पूज्यति भक्त्या तु स याति वैकुण्ठमध्यमम्। शिवपूजां करोति यः कार्तिके पूर्णिमे नरः स पापवर्जितो भूत्वा शङ्करस्य पदं व्रजेत्। देवदेव नमस्तुभ्यं त्रैलोक्यहितकारकः। दीपावलिं प्रयच्छ त्वं मम सौभाग्यवर्धये। ॐ नमस्तु देवदेवाय त्रिलोकीमङ्गलाय च। कार्तिके पूर्णियां चैव दीपदानं प्रयच्छ मे। गंगायां यत्र देवास्ते दीपान यंत्रः समर्पयन् तत्र मां सन्निधिं देहि हर महेश्वर माधव।
हरिब्रह्मा महेशस्य त्रिमूर्तिस्त्रिगुणात्मकः कार्तिके पूर्णिमायां च पूजितो मम दायकः। गंगास्नानं दीपदानं विष्णुध्यानं विशेषतः यः करोति नरो भक्त्या स याति परमां गतिम्। यस्यां रात्रौ दीपानि गंगायां दीप्यते नरः तस्य पुण्यफलं प्राहुर् स्वमेधशतं समम्। कार्तिके मासि पुण्यायां दीपदानं महाफलम्। यः कुर्यात् सर्वपापेभ्यः स मुक्तो नात्र संशयः। तुलसीदलकः पूज्यं विष्णुपादाम्बुजं हरिं यः पूज्यति भक्त्या तु स याति वैकुण्ठमध्यमम्। शिवपूजां करोति यः कार्तिके पूर्णिमे नरः स पापवर्जितो भूत्वा शङ्करस्य पदं व्रजेत्। देवदेव नमस्तुभ्यं त्रैलोक्यहितकारकः। दीपावलिं प्रियच्छ त्वं मम सौभाग्यवर्धये। ॐ नमस्तु देवदेवाय त्रिलोकीमङ्गलाय च। कार्तिके पूर्णियां चैव दीपदानं प्रियच्छ मे। गंगायां यत्र देवास्ते दीपान् यन्त्रः समर्पयन् तत्र मां सन्निधिं देहि हर महेश्वर माधव। हरिब्रह्मा महेशस्य त्रिमूर्तिस्त्रिगुणात्मकः कार्तिके पूर्णिमायां च पूजितो मम दायकः। गंगास्नानं दीपदानं विष्णुध्यानं विशेषतः यः करोति नरो भक्त्या स याति परमां गतिम्। यस्यां रात्रौ दीपानि गंगायां दीप्यते नरः तस्य पुण्यफलं प्राहुर् स्वमेधशतं समम्। कार्तिके मासि पुण्यायां दीपदानं महाफलम्। यः कुर्यात् सर्वपापेभ्यः स मुक्तो नात्र संशयः। तुलसीदलकः पूज्यं विष्णुपादाम्बुजं हरिं यः पूज्यति भक्त्या तु स याति वैकुण्ठमध्यमम्। शिवपूजां करोति यः कार्तिके पूर्णिमे नरः स पापवर्जितो भूत्वा शङ्करस्य पदं व्रजेत्। देवदेव नमस्तुभ्यं त्रैलोक्यहितकारकः। दीपावलिं प्रियच्छ त्वं मम सौभाग्यवर्धये। ॐ नमस्तु देवदेवाय त्रिलोकीमङ्गलाय च। कार्तिके पूर्णियां चैव दीपदानं प्रियच्छ मे। गंगायां यत्र देवास्ते दीपान् यन्त्रः समर्पयन् तत्र मां सन्निधिं देहि हर महेश्वर माधव। हरिब्रह्मा महेशस्य त्रिमूर्तिस्त्रिगुणात्मकः कार्तिके पूर्णिमायां च पूजितो मम दायकः। गंगास्नानं दीपदानं विष्णुध्यानं विशेषतः यः करोति नरो भक्त्या स याति परमां गतिम्। यस्यां रात्रौ दीपानि गंगायां दीप्यते नरः तस्य पुण्यफलं प्राहुर् स्वमेधशतं समम्। कार्तिके मासि पुण्यायां दीपदानं महाफलम्। यः कुर्यात् सर्वपापेभ्यः स मुक्तो नात्र संशयः। तुलसीदलकः पूज्यं विष्णुपादाम्बुजं हरिं यः पूज्यति भक्त्या तु स याति वैकुण्ठमध्यमम्। शिवपूजां करोति यः कार्तिके पूर्णिमे नरः स पापवर्जितो भूत्वा शङ्करस्य पदं व्रजेत्। देवदेव नमस्तुभ्यं त्रैलोक्यहितकारकः। दीपावलिं प्रियच्छ त्वं मम सौभाग्यवर्धये। ॐ नमस्तु देवदेवाय त्रिलोकीमङ्गलाय च। कार्तिके पूर्णियां चैव दीपदानं प्रियच्छ मे। गंगायां यत्र देवास्ते दीपान् यन्त्रः समर्पयन् तत्र मां सन्निधिं देहि हर महेश्वर माधव। हरिब्रह्मा महेशस्य त्रिमूर्तिस्त्रिगुणात्मकः कार्तिके पूर्णिमायां च पूजितो मम दायकः। गंगास्नानं दीपदानं
विष्णुध्यानं विशेषतः यः करोति नरो भक्त्या स याति परमां गतिं। यस्यां रात्रौ दीपानि गंगायां दीप्यते नरः तस्य पुण्यफलं प्राहुर् स्वमेधशतं समम्। कार्तिके मासि पुण्यायां दीपदानं महाफलम्। यः कुर्यात् सर्वपापेभ्यः स मुक्तो नात्र संशयः। तुलसीदलकः पूज्यं विष्णुपादाम्बुजं हरिं। यः पूज्यति भक्त्या तु स याति वैकुण्ठमध्यमम्। शिवपूजां करोति यः कार्तिके पूर्णिमे नरः स पापवर्जितो भूत्वा शङ्करस्य पदं व्रजेत्। देवदेव नमस्तुभ्यं त्रैलोक्यहितकारकः। दीपावलिं प्रियच्छ त्वं मम सौभाग्यवर्धये। ॐ नमस्तु देवदेवाय त्रिलोकीमङ्गलाय च। कार्तिके पूर्णियां चैव दीपदानं प्रियच्छ मे। गंगायां यत्र देवास्ते दीपान् यन्त्रः समर्पयन् तत्र मां सन्निधिं देहि हर महेश्वर माधव। हरि ब्रह्मा महेशस्य त्रिमूर्तिस्त्रिगुणात्मकः। कार्तिके पूर्णिमायां च पूजितो मम दायकः। गंगा स्नानं दीपदानं विष्णुध्यानं विशेषतः यः करोति नरो भक्त्या स याति परमां गतिं। यस्यां रात्रौ दीपानि गंगायां दीप्यते नरः तस्य पुण्यफलं प्राहुर् स्वमेधशतं समम्। कार्तिके मासि पुण्यायां दीपदानं महाफलम्। यः कुर्यात् सर्वपापेभ्यः स मुक्तो नात्र संशयः। तुलसीदलकः पूज्यं विष्णुपादाम्बुजं हरिं। यः पूज्यति भक्त्या तु स याति वैकुण्ठमध्यमम्। शिवपूजां करोति यः कार्तिके पूर्णिमे नरः स पापवर्जितो भूत्वा शङ्करस्य पदं व्रजेत्। देवदेव नमस्तुभ्यं त्रैलोक्यहितकारकः। दीपावलिं प्रियच्छ त्वं मम सौभाग्यवर्धये। इति श्री देवदीपावलिस्तोत्रम् श्री महादेवार्पणमस्तु। ओम श्री महादेवाय नमः।